गौरीपुत्रं विनायकं भक्तावासस्मरे नित्यम् आयुर्कामा च सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं कृतीयतं कृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्भुजम् गम्बोदलं पञ्चमं च षष्ठं विकटमेरसं सप्तमं विघ्नराजं च धूम्रवर्णं प्रकाशकं नवमं बालचन्द्रं च दशमं धूमिवायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि कृष्णं यज्ञपते नमः नच्च विघ्नभयं तस्य सर्वसिद्धिर्बलं प्रभो विद्याति लभते विद्या दयाति लभते धनं पुत्राति लभते पुत्रा दक्षाति लभते धनं जपे गणपतिं स्तोत्रं सर्वं मासैकडं ब्रवे संवत्सरेण सिद्धिं च प्रगतेनार्थसञ्चयः अश्वभ्यो